त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं
नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं ह्रौं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमान स्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्तमान स्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमान स्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्तमान स्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमान स्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्तमान स्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमान स्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्तमान स्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमान स्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ
ॐ नमो भगवते वड्डमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वड्डमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वड्डमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वड्डमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वड्डमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः।
ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः
स्वाहा। ॐ नमो भगवते वर्धमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणिताय ईदृष्टिविषयान् मुनीन् ते वर्धमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणिताय ईदृष्टिविषयान् मुनीन् ते वर्धमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणिताय ईदृष्टिविषयान् मुनीन् ते वर्धमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणिताय ईदृष्टिविषयान् मुनीन् ते वर्धमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम्
ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असि आवसा नमः स्वाहा। ॐ नमो भगवते वर्धमानस्वामिस् सर्वसमिहितं कुरु कुरु स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं झ्रौं झ्रौं नमः स्वाहा। ॐ ह्रीं अर्हं नमो दिट्ठिविसाणं स्थावरजङ्गमवायुकृति मम सकलविषं यद्भक्तेः अप्रणेमिताय ईदृष्टिविषयान् मुनिन् ते वर्तमानस्वामी सर्वहितं कुरु कुरु स्वाहा।
ॐ ह्रां ह्रीं ह्रूं ह्रौं रः असियावसा नमः स्वाहा। ॐ नमो भगवते वर्धमानसामिस्य सर्वसमिहितं कुरु कुरु स्वाहा।